त्वमेका भवानी गतिस्त्वं गतिस्त्वं त्वमेका भवानी भगवती। जय दुर्गायै नमो नमः। अभयपादपद्मे ध्यानपुष्पाञ्जलिं समर्पयामि। हरि ओम्। पुनः ध्यानपुष्पाञ्जलिं गृहीत्वा हृदये भगवतः श्री महालक्ष्मी ध्यायेत्। गोटे गोटे फुलं देऊ। हुंग जासा पद्मासनस्तांग विपुलकटितटे पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरनमितां शुक्लवस्त्रोत्तरीया सा लक्ष्मी दिव्यै गजेन्द्रै मणिमयखचितै स्नापिता हेमकुम्भे नित्यं स्था पद्महस्ता वसतु मम गृहे सर्वमाङ्गल्यजुकताम्। हिरण्यवर्णां हरिणीः सुवर्णरतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह। ॐ श्रीं महालक्ष्मी नमो नमः। अभयपादपद्मे ध्यानपुष्पाञ्जलिं समर्पयामि। हरि ओम्। पैसा पकी फोन पर भी 10 टका दे रहा दे दे। राजराजेश्वरी महालक्ष्मी प्राणः सुप्रतिष्ठितं वरदो भव। पञ्चदशर्च सुक्ताम् आनन्दकरदमचिक्लितन्दिरासुतम् इति ऋषयः। अनुष्टुपादि छन्दांसि। श्रीं महालक्ष्मीर्देवताः। भगवती श्री महालक्ष्मी प्रीत्यर्थी श्रीसूक्ति स्नाने विनियोगं ध्यानम्। जासा पद्मासनस्तां विपुलकटितटे पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरनमिता शुभ्रवस्त्रोत्तरीया सा लक्ष्मी दिव्यै गजेन्द्रै मणिमयखचितै स्नापिता हेमकुम्भे नित्यं स्था पद्महस्ता वसतु मम गृहे सर्वमाङ्गल्यजगताम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यबिन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्याम् हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये श्रीमा देवीर्जुषतां काङ्क्षस्मितां हिरण्यप्राकारामद्रां ज्वलन्ती तृप्तां तर्पयन्तीं पदमिस्थितां पद्मवर्णामतामिहोपह्वये श्रियं चन्द्रां प्रभासदससं ज्वलन्तीं श्रियं लोकदेवजुष्टामुदारां तां पद्मनीमि शरणं महं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे। आदित्यवरणे तपसोऽधिजातो। जळीय। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तो मयन्तरायश्च बाह्य अलक्ष्मीः उपेतु मम देव सकः कीर्तिश्च मणिना सह प्रादुर्भूतस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे। पिपासामलं ज्येष्ठामलक्ष्मीं अवधिमसमृद्धिं च सर्वाणीनुदमे गृहात् गन्धद्वारदुराधरसा नित्यपृष्टां करिष्यिणीम् ईश्वरीं सर्वभूतानं तामिहोपह्वये श्रियं मनसः काममाकूतिं वाच सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रतञ्जसः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपत्सृजन्तु सिग्धानि चिक्लितवस मे गृहे निज देवीं मातरं श्रियं वासय मे कुले। नाद्रा पुष्करिणीं पुष्टि पिङ्गळं पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह। नाद्राजकरिणीं जष्टि सुवर्णं हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह। तां आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यप्रभूतं गावोदस्ति स्वनबिन्देयं पुरुषाणां जसुचि प्रयतो भृत्वा जुहुयादज्यमन्वहं सुक्तं पञ्चदशर्चं च श्रीकाम सततं जपेत्। हरिः ओं। शान्तिः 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 इति ऋग्वेदीय श्रीसूक्तं सम्पूर्णम्। हरिः ओं। हिरण्यवर्णां हरिणी सुवर्णजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह। ॐ श्रीं महालक्ष्मीः एषः आसनं नमः। ॐ हिरण्यवर्णां हरिणी सुवर्णजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह। श्रीं महालक्ष्मी पदासनं नमः। ॐ हिरण्यवर्णां हरिणी सुवर्णजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवह। ॐ श्रीं महालक्ष्मी एषः पद्यं नमः। शिरसे अर्घ्यं स्वाहां अर्घ्यान्तरं प्रतिहिङ्गाचमनीयं स्वधा। त्वं गन्धद्वारा दुराधरसा नित्यपृष्टां करिष्यणीः ईश्वरी सर्वभूतानां त्वामिहोपहुहि श्रियम्। ॐ श्रीं महालक्ष्मी गन्धं नमः। सिन्धुरेव तध्वनिषु घना स्वाता प्रमीयं रतयन्ति जिह्वा मृतस्य धार रुसो न बाजी तस्तानुगर्णमिभू पिन्यमानः। हरिः ओं। श्रीं महालक्ष्मी एष सिन्दूरं समर्पयामि। ॐ श्रियश्च ते लक्ष्मीश्च पत्न्यां बहुरात्रि परसो नक्षत्राणां रूपमस्योन्व्यक्तमिशानिशाणमुम्मैशाण सर्वलोकं मयिशाणं श्रीं महालक्ष्मी वस्त्रं तुभ्यं समर्पयामि। हरिः ओं। हिरण्यवर्णां हरिणी सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम् आवहं श्रीं महालक्ष्मीः आभरणं समर्पयामि। ततो जलधारा दद्यात्। हिरण्यगर्भगर्भस्थं हेमबीजविभावसोऽनन्तपुण्यफलदं मनसन्ति प्रस्तमे। ॐ श्रीं महालक्ष्मी साभरणं तुभ्यं समर्पयामि। ततो आचमनीयं स्वधा। ॐ वनस्पतिरसो दिव्यं गन्धाढ्यासु मनोहर अघ्रेयो सर्वदेवानां धूपयो प्रतिगृह्यताम्। ॐ श्रीं महालक्ष्मी धूपं स्वाहां धूपन्ते प्रतिः आचमनीयं स्वधा। गन्धं नमः पुष्पाणि वौषट धूपदीपः मल्यमच्छावदनार्थी सर्वभणार्थी प्रतीव पुष्पाञ्जलिः वौषटः। वैष्णव नामगणये नमः। वैष्णव नामगणी आवाहयामि। अत्रागच्छ भूदीप। देवरूपस्त्वं कर्मसाक्षी हविघ्नकृत् यावत् कर्म समाप्ति स्यात् तावत् त्वं स्वस्तिरोर्भवः। ॐ अखण्डदीपधाराय नमः। अखण्डदीपधाराय नमः। अखण्डदीपधाराय नमः। तव श्रीचरणारविन्दजुगले ध्यानपुष्पाञ्जलिं समर्पयामि। मन्त्रस्य कौशस्य विरूपाक्षर्षिः त्रिष्टुपुछन्द अङ्गविजग्निकशक्तिः घृतकल्लोलप्रवर होम कर्मणि विनियोगं वैष्णवनामाग्नि नमः। वैष्णवनामाग्नि आसनपदासनं अर्घ्य कवलनैवेद्यं स्वाहा। इदं वैष्णवनामाग्नये वैश्वानराय विद्महे विरूपाक्षाय धीमहि तन्नो वह्निः प्रचोदयात्। स्वाहा। इदं वैष्णवनामाग्नये ॐ वैश्वानराय विद्महे विरूपाक्षाय धीमहि तन्नो वह्निः प्रचोदयात्। स्वाहा। इदं वैष्णवनामाग्नये ॐ वैश्वानराय विद्महे विरूपाक्षाय धीमहि तन्नो वह्निः प्रचोदयात्। स्वाहा। इदं वैष्णवनामाग्नये ॐ ध्यानपुष्पं गृहीत्वा प्रार्थयेत्। भक्ताभीष्टफलप्रदं सुमनसा संसारबन्धच्छिदं मायातीतगुणत्रयं निततनो ब्रह्मादिभिः वन्दितम्। यज्ञस्य कलितापदाब्जदलने यस्सावने संस्थितम् धैतं भवतारकं हरिहर श्रीयज्ञनारायणम्। यज्ञनारायणाय अभयपादपद्मे ध्यानपुष्पाञ्जलिं समर्पयामि। ಎರಡು ಕೊತ್ತಳಿದಲ್ಲಿ यज्ञनारायणाय नैवेद्यं स्वाहं प्राणाय स्वाहा अपानाय स्वाहं मेनाय स्वाहं उदानाय स्वाहं समनाय स्वाहा। वैश्वानराय विद्महे विरूपाक्षाय धीमहि तन्नो वह्निः प्रचोदयात्। स्वाहा। इदं वैष्णवनामाग्नये वैश्वानराय विद्महे विरूपाक्षाय धीमहि तन्नो वह्निः प्रचोदयात्। स्वाहा। इदं वैष्णवनामाग्नये वैश्वानराय विद्महे विरूपाक्षाय धीमहि तन्नो वह्निः प्रचोदयात्। स्वाहा। इदं वैष्णवनामाग्नये वैश्वानराय विद्महे विरूपाक्षाय धीमहि तन्नो वह्निः प्रचोदयात्। स्वाहा। इदं वैष्णवनामाग्नये प्रजापतये स्वाहा। इदं प्रजापतये इन्द्राय स्वाहा। इदं इन्द्राय सोमाय स्वाहा। इदं सोमाय अगनये स्वाहा। इदं अगनये अन्तरिक्षाय स्वाहा। इदं अन्तरिक्षाय स्वस्ति पुण्याहं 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 एवमस्तु विज्ञापयामुच्यतां गोब्राह्मणेभ्य शुभं भवतु। रज्ञवजानक सन्तिर्भवतु कौशिकस्य गोत्रस्य पीताम्बरदेव शर्मा तस्य धर्मपत्न्या कौशिकस्य गोत्रस्य दीप्तिमयी दिव्याः वल्यो दाम्पत्यानां सदारपत्यादिनां भगवती श्रीमहालक्ष्मी प्रीत्यर्थे हवनकर्म आरंभ क्रियते यदा तदा तारवारग्रह नक्षत्र अमृतजवातु सर्वे नवग्रहा एकादशस्थ फलदा भवन्तु। शुभं भवतु शुभं भवतु शुभानिर्भवन्तु। ओं भू स्वाहा इदं भूमगणये ओं भुवा स्वाहा इदं भुवा वायवे ओं स्व स्वाहा इदं स्वसूर्याय ओं भूर्भुवस्व स्वाहा इदं अग्निवायु सूर्येभ्यं रं वैश्वानराय जातवेद या भोलिताख्य सर्वकर्माणि साधय साधय स्वाहा इदं अग्निवैश्वानराय ॐ गं गणनायकाय स्वाहा इदं गणनायकाय। ओं बं वरुणाय स्वाहा। इदं वरुणाय सद्यदेव प्रत्यदेव सहितायं आदित्यादिनवग्रहेभ्य स्वाहा। इदं आदित्यादिनवग्रहेभ्य ॐ इन्द्रादिदश दिगपाळेभ्य स्वाहा। इदं इन्द्रादिदश दिगपाळेभ्य ॐ ग्रामदेवतायै स्वाहा। इदं ग्रामदेवतायै सहस्रशीर्ष पुरुष सहस्रक्ष सहस्रपात् शभूमिं सर्वतं मृत्वा स्वाहा। इदं नारायणाय ॐ नमो नारायणाय स्वाहा। इदं नारायणाय ॐ नमो नारायणाय स्वाहा। इदं नारायणाय श्रीं ह्रीं श्रीं कमले कमलालयी प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। इदं महालक्ष्मीदेव्यै ॐ श्रीं ह्रीं श्रीं कमले कमलालयी प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। इदं महालक्ष्मीदेव्यै ॐ श्रीं ह्रीं श्रीं कमले कमलालयी प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। इदं महालक्ष्मीदेव्यै तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् स्वाहा। इदं नमः शिवाय महारुद्राय ॐ भगवती पार्वती देव्यै स्वाहा। इदं पार्वती देव्यै ॐ गं गणनायकाय स्वाहा। इदं गणनायकाय ॐ कं कार्तिकेयाय स्वाहा। इदं कार्तिकेयाय ॐ कं कीर्तिमुखाय स्वाहा। इदं कीर्तिमुखाय ॐ नन्दिने स्वाहा। इदं नन्दिने ॐ भृङ्गिणे स्वाहा। इदं भृङ्गिणे शिव सपरिवारेभ्यः स्वाहा। इदं शिव सपरिवारेभ्यः ॐ ब्रह्मणे स्वाहा। इदं ब्रह्मणे सावित्रीदेव्यै स्वाहा। इदं सावित्रीदेव्यै ॐ गायत्रीदेव्यै स्वाहा। इदं गायत्रीदेव्यै ॐ ह्रीं भगवादिनी भगवती महासरस्वती देव्यै स्वाहा। इदं महासरस्वती देव्यै ब्रह्मा विष्णु महेश्वर देवताभ्यो होमे सन्तुष्टवरदो भव यजमानवरदो भव यस्यार्थे क्रियते होम तस्य सिद्धिः प्रयश्च मे। हरिः ॐ श्रीं महालक्ष्मीः स्वाहा। इदं महालक्ष्मीः श्री श्रियं सुकृतेन भवनी स्वलक्ष्मीः पापात्मनं कृतधियां हृदये सुबुद्धिः श्रद्धा सतं कुलजन प्रभवस्य लज्जा तं त्वं न तस्म परिपालय देवी विश्वम्। हरिः ॐ श्रीं महालक्ष्मी नमो नमः। ॐ प्रकृत्यै स्वाहा। इदं महालक्ष्मीदेव्यै ॐ विकृत्यै स्वाहा। इदं महालक्ष्मीदेव्यै ॐ विद्यायै स्वाहा। इदं महालक्ष्मीदेव्यै ॐ सर्वभूतहितप्रदायै स्वाहा स्वाहा। इदं महालक्ष्मीदेव्यै ॐ श्रद्धायै स्वाहा। इदं महालक्ष्मीदेव्यै ॐ विभूत्यै स्वाहा। इदं महालक्ष्मीदेव्यै ॐ सुरभ्यै स्वाहा। इदं महालक्ष्मीदेव्यै ॐ परमात्मिकायै स्वाहा। इदं महालक्ष्मीदेव्यै ॐ वाच्यै स्वाहा। इदं महालक्ष्मीदेव्यै पद्मालयायै स्वाहा। इदं महालक्ष्मीदेव्यै पद्मायै स्वाहा। इदं महालक्ष्मीदेव्यै शुचये स्वाहा। इदं महालक्ष्मीदेव्यै स्वाहायै स्वाहा। इदं महालक्ष्मीदेव्यै स्वधायै स्वाहा। इदं महालक्ष्मीदेव्यै ॐ सुधायै स्वाहा। इदं महालक्ष्मीदेव्यै धन्यायै स्वाहा। इदं महालक्ष्मीदेव्यै हिरण्मय्यै स्वाहा। इदं महालक्ष्मीदेव्यै ॐ लक्ष्मी स्वाहा। इदं महालक्ष्मीदेव्यै नित्यपुष्टायै स्वाहा। इदं महालक्ष्मीदेव्यै विभावर्ज्यै स्वाहा। इदं महालक्ष्मीदेव्यै ॐ आदित्यै स्वाहा। इदं महालक्ष्मीदेव्यै ॐ आदित्यै स्वाहा। इदं महालक्ष्मीदेव्यै दीप्तायै स्वाहा। इदं महालक्ष्मीदेव्यै ॐ वसुधायै स्वाहा। इदं महालक्ष्मीदेव्यै वसुधारिण्यै स्वाहा। इदं महालक्ष्मीदेव्यै ॐ कमलायै स्वाहा। इदं महालक्ष्मीदेव्यै ॐ दत्यै स्वाहा। इदं महालक्ष्मीदेव्यै पद्मिन्यै स्वाहा। इदं महालक्ष्मीदेव्यै पद्मगन्धिन्यै स्वाहा। इदं महालक्ष्मीदेव्यै पुण्यगन्धायै स्वाहा। इदं महालक्ष्मीदेव्यै सुप्रसन्नायै स्वाहा। इदं महालक्ष्मीदेव्यै ॐ प्रसादाभिमुखै स्वाहा। इदं महालक्ष्मीदेव्यै। ओं प्रभाभ्यै स्वाहा इदं महालक्ष्मीदेव्यै चन्द्रवदनायै स्वाहा इदं महालक्ष्मीदेव्यै चन्द्रायै स्वाहा इदं महालक्ष्मीदेव्यै चन्द्रसहोदर्यै स्वाहा इदं महालक्ष्मीदेव्यै चतुर्भुजायै स्वाहा इदं महालक्ष्मीः देव्यै। हरिः ओम्। इन्दिरायै स्वाहा इदं महालक्ष्मीदेव्यै इन्दुशीतलायै स्वाहा इदं महालक्ष्मीदेव्यै आह्लादजनन्यै स्वाहा इदं महालक्ष्मीदेव्यै पुष्ट्यै स्वाहा इदं महालक्ष्मीदेव्यै शिवायै स्वाहा इदं महालक्ष्मीदेव्यै शिवपर्यै स्वाहा इदं महालक्ष्मीदेव्यै सत्यै स्वाहा इदं महालक्ष्मीदेव्यै विमलायै स्वाहा इदं महालक्ष्मीदेव्यै विश्वजनन्यै स्वाहा इदं महालक्ष्मीदेव्यै तुष्टयै स्वाहा इदं महालक्ष्मीदेव्यै दारिद्र्यनाशिन्यै स्वाहा इदं महालक्ष्मीदेव्यै ओम प्रीति पुष्करिण्यै स्वाहा इदं महालक्ष्मीदेव्यै शान्तायै स्वाहा इदं महालक्ष्मीदेव्यै शुक्लमल्ल्याम्बरायै स्वाहा इदं महालक्ष्मीदेव्यै श्रियै स्वाहा इदं महालक्ष्मीदेव्यै भास्कर्यै स्वाहा इदं महालक्ष्मीदेव्यै बिल्वनिलयायै स्वाहा इदं महालक्ष्मीदेव्यै वरारोहायै स्वाहा इदं महालक्ष्मीदेव्यै यशस्विन्यै स्वाहा इदं महालक्ष्मीः देव्यै। ओम वसुंधरायै स्वाहा इदं महालक्ष्मीदेव्यै उदारंगायै स्वाहा इदं महालक्ष्मीदेव्यै हरिण्यै स्वाहा इदं महालक्ष्मीदेव्यै हेममालिन्यै स्वाहा इदं महालक्ष्मीदेव्यै धनधान्यकर्यै स्वाहा इदं महालक्ष्मीदेव्यै सिद्धायै स्वाहा इदं महालक्ष्मीदेव्यै सदा सौम्यायै स्वाहा इदं महालक्ष्मीदेव्यै शुभप्रदायै स्वाहा इदं महालक्ष्मीदेव्यै नृपविस्मङ्गतायै स्वाहा इदं महालक्ष्मीदेव्यै सुनन्दायै स्वाहा इदं महालक्ष्मीदेव्यै वरलक्ष्मीः स्वाहा इदं महालक्ष्मीदेव्यै वसुप्रदायै स्वाहा इदं महालक्ष्मीदेव्यै शुभायै स्वाहा इदं महालक्ष्मीदेव्यै। हरि ओं हिरण्यप्राकार्यै स्वाहा इदं महालक्ष्मीदेव्यै ओं समुद्रतनयायै स्वाहा इदं महालक्ष्मीदेव्यै ओं जयायै स्वाहा इदं महालक्ष्मीदेव्यै ओं मङ्गलायै देव्यै स्वाहा इदं महालक्ष्मीदेव्यै त्रिकाल ज्ञान संपन्नायै स्वाहा इदं महालक्ष्मीदेव्यै ओं भुवनेश्वर्यै स्वाहा इदं महालक्ष्मीदेव्यै महालक्ष्मी होमे संतुष्ट वरदो भव यजमान वरदो भव यस्यार्थक्रियते होमं तस्य सिद्धिः प्रयश्च मे। ओं ह्रीं महाकालिकायै स्वाहा इदं महाकालिकायै ओं ह्रीं महाकालिकायै स्वाहा इदं महाकालिकायै ओं ह्रीं महाकालिकायै स्वाहा इदं महाकालिकायै ओं ह्रीं भगवादिनी भगवती महासरस्वत्यै स्वाहा महासरस्वत्यै ओं ह्रीं भगवादिनी भगवती महासरस्वत्यै स्वाहा महासरस्वत्यै ओं ह्रीं भगवादिनी भगवती महासरस्वत्यै स्वाहा इदं महासरस्वत्यै। हरिः ओं तिष्ठं वयं मे समुपस्थितं दुर्गे भगवती समय स्वाहा इदं दुर्गायै। ओं ऐं क्लीं क्लीं चामुण्डायै विच्चे स्वाहा नमस्ते। ओं क्लीं जगन्नाथाय स्वाहा जगन्नाथाय बलदेवाय स्वाहा बलदेवाय सुभद्रायै स्वाहा सुभद्रायै सुदर्शनाय स्वाहा सुदर्शनाय। ओं श्रीं कमलायै स्वाहा कमलायै ह्रीं विमलायै स्वाहा विमलायै चक्रस्वरूपिणी श्री सुभद्रायै स्वाहा सुभद्रायै श्रीदेव्यै स्वाहा श्रीदेव्यै ओं भूदेव्यै स्वाहा भूदेव्यै ओं मदनमोहनाय स्वाहा मदनमोहनाय। हरि ओं नमः शिवाय। श्री लोकनाथाय स्वाहा लोकनाथाय तस्य पार्वतीदेव्यै स्वाहा पार्वतीदेव्यै ओं मङ्गलायै स्वाहा मङ्गलायै वाटमङ्गलायै स्वाहा वाटमङ्गलायै ओं तारिण्यै स्वाहा तारिण्यै विरजायै स्वाहा विरजायै सारळायै स्वाहा सारळायै चर्चिकायै स्वाहा चर्चिकायै भगवत्यै स्वाहा भगवत्यै समलेश्वर्यै स्वाहा समलेश्वर्यै तारातारिण्यै स्वाहा तारातारिण्यै कटकचण्डिकायै स्वाहा कटकचण्डिकायै गडचण्डिकायै स्वाहा। देवताहं वटुग्रहणे विधियोगः श्री ब्रह्मा नमः। ओम चन्दनस्य महापुण्य पवित्र पापनाशनः आपदाहरते नित्यं लक्ष्मी वस्यन्ति सर्वदा। श्री विष्णुः श्री विष्णुः श्री विष्णुः वयमारभ्रगरमारभ्य सुभगं भवतु सुभगं भवतु सुभाजं भवतु। नमस्कारं सर्वमङ्गल्यमङ्गल्ये वरेण्यं वरदं सुभानारायणं नमस्कृत्य सर्वकर्माणि कामैः अभिवृद्ध्यर्थसिद्ध्यर्थं पूजयितुं दासुरासुरैः सर्वविघ्नविनाशाय गणाधिपतये नमः। सर्वविघ्नविनाशाय सर्वमङ्गलहेतवे पार्वतीप्रियपुत्राय गणेशाय नमो नमः। श्रीमद् श्री महागणाधिपतये नमः। वाणी हिरण्यगर्भाभ्यां नमः। ओम सतीपुरन्दराभ्यां नमः। ओम उमामहेश्वराभ्यां नमः। लक्ष्मी नारायणाभ्यां नमः। मातृपितृचरणकमलेभ्यो नमः। ओम स्थानदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ओम इष्टदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वाभ्यं देवीभ्यो नमः। एतत्कर्मप्रधानदेवता भगवती श्री राजराजेश्वरी महालक्ष्मी नमो नमः। ओम कंदीपलग्ना सुधीर तदेव ताराबळग चन्द्रबळग तदेव विद्यावलङ्गै भवळं तदेव लक्ष्मीपतिघ्रे युग्मं स्मरामि। यस्मै श्रियं सुकृतेन भवने स्वलक्ष्मी पापात्मनं कृतधियां हृदये सुबुद्धि श्रद्धा सतत कुलजन प्रभवस्य मध्या तन्त्वं तस्म परिभा लयदे विश्व। श्री लक्ष्मी नारायण अवयपादमे ध्यान पुष्पांजलि समर्पयामि नमस्करोमि। କୁମାର ଉତ୍ସବ ପାଖରେ ବୋଧେ ଭାଇ ଅଛି। मातङ्गी भुवनेश्वरी ସେ ଏପଟକୁ ଆସ, ଭିତରକୁ ଆସ। ଭୈରବୀ ତାରା ଛିନ୍ନ ଶିରୋଦରା ଭବନ୍ତି ଶ୍ୟାମ ସୁନ୍ଦରୀ ଦାମନା ପ୍ରଭବନ୍ତି ବଞ୍ଚିତ ଫଳಂ यस्य प्रसादं विना त्वं वन्दे शिवरूपिण निज सर्वार्थसिद्धि प्रदानं अनन्ता संसार। हरि श्री महालक्ष्मी नमो नमः। अभय पादपदमे ध्यानं जल समर्पयामि। ओम नमस्करोमि। तथा विपिन संगीत करवो मुदा भीरी नारी बदन कमला स्वाद मधुप रमा संभोग ब्रह्म सुरपति गणेशाच्युत पदौ प्रभु जगन्नाथ स्वामी नयन पथगामी भवतु मे। जगन्नाथ स्वामी नयन पथगामी भवतु मे। प्रभु जगन्नाथ स्वामी नयन पथगामी भवतु मे। पुरुषोत्तम श्री जगन्नाथाय नमो नमः। अभय पादपद्मे ध्यान पुष्पांजलिं समर्पयामि। पुनः ध्यान पुष्पांजलिं गृहीत्वा भगवत श्री महारुद्राय ध्याये। ବାପୁକୁ ପଠାନ୍ତୁ। का रचितानि न च स्तोत्रादिहे न च घ्राणनेत्रे न च भूम्यभूमि न तेजो न वायु चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं चिदानन्दरूपं शिवोऽहं शिवोऽहं। नमः शिवाय महारुद्राय नमः। पादपद्मे ध्यान पुष्पांजलिं समर्पयामि। पुरुषोत्तमं नमो भगवते वासुदेवाय स्वाहा नमः वासुदेवाय नमः प्रभो सपुराणकमस्य विश्वस्य परं विधानस्य नासिमध्यं च परं च धाम त्यागतं विश्वमनन्तरूपं नमो भगवते वासुदेवाय स्वाहा नमः वासुदेवाय वायुजगमनिवरुणसङ्गप्रजापतिस्तमर्पितामहः नमो नमस्तेषु सहस्रकृत्य पुनश्च भूयो नमो नमस्ते नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय नमः पुरस्तपृष्ठनस्ते नमस्तुते सर्वतैव सर्वा अनन्तवीर्यमितविक्रमस्तं सर्वसमाप्नोति ततोऽसि सर्वं नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय सखीति मत्वा प्रदवं दुग्धं हे कृष्ण हे जाधव हे सीतेति अजानता महिमानं तवेदं मया प्रमादात् प्रणयेन वाप्यो नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय वच्चापासतमसत्कृतोऽसि यार सज्जासं भोजनेषु एकादमर्पितसमक्षं तथ्यामयि त्वामहं प्रमीयं नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय पितासि लोकस्य चराचरस्य तमस्य पूज्यस्य गुरुर्गरीयन्तस्तामुस्तवेदिकदिगुदन्या लोकत्रयेभ्य तदिव प्रभावं नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमिष्टमीड्यं विदेव पुत्रस्य सखैव सख्युभ्यभ्यासिदेव नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय अदृष्टपूर्वं तस्मै दृष्ट्वा भयेन च प्रभूतं मनो मे तदैव विदर्शय देव रूपं प्रसिद्ध देवेश जगन्निवास नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय किरणिनं चक्रहस्तमिच्छामि नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय भगवान् मया प्रसन्नेन वासुदेवं रूपं दर्शितमात्मयोगात् अजोमयं विश्वमनन्तमाद्यं जन्मितदृष्टपूर्वं नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय नमः तमो वीरुभिरेव रूपं सत्यहं लोके द्रष्टुजन्नेन कुरु प्रवीरं नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय देवतामजमीमूढभावदृष्टारूपं घोरमिदृण्मभेदं व्यापेत विविधमनापुनस्तं तदेव मे रूपमिदं नमस्यं नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय सत्यवाय वासुदेवस्तुतकुता स्वगृहं दर्शयमास मुय्यङ्गस्वासयामास भीतमेन उत्त्वापुनं संयवपुरमहात्मा नमो भगवते वासुदेवाय। स्वाहा इदं वासुदेवाय वासुदेवाय दृष्टिदं मानुषं रूपं तव सम्यक् जनार्दनं इदानीं सम्भृतं भजेतं प्रकृतिगतः नमो भगवते वासुदेवाय स्वाहा इदं वासुदेवाय श्री भगवान् वासुदेव रूपं दृष्टवादस्य देवापस्य रूपस्य नित्यदर्शनकाङ्क्षिणं नमो भगवते वासुदेवाय स्वाहा इदं वासुदेवाय। नाहं वेदेन तपसा नुदानेन न त्यज्यया शक्य एवं विदो द्रष्टुं दृष्टवानसि मन्यथा नमो भगवते वासुदेवाय स्वाहा इदं वासुदेवाय। मव्यात्मया सख्य अहमेव विदुर्जुन ज्ञातं द्रष्टुं च तत्त्वेन प्रविष्टश्च परन्तप नमो भगवते वासुदेवाय। यदि सत्यमसत्यं दुर्गे भगवती स्वाहा जय दुर्गायै ओम ह्रीं महाकालिकायै स्वाहा महाकालिकायै ओम ह्रीं महासरस्वती स्वाहा महासरस्वती ओम श्रीं महालक्ष्मी स्वाहा महालक्ष्मी। ओम ऐं क्लीं चामुण्डायै स्वाहा नमश्चण्डिकायै महालक्ष्मी महाकाली महासरस्वती ओम सन्तुष्टवरदो भवङ्गदवरदो भवस्यार्थ क्रियते होम तस्य सिद्धिः मे। ओम क्लीं जगन्नाथ सपरिवाराय स्वाहा जगन्नाथाय वाहिता सर्वदेवेभ्यः स्वाहा सर्वदेवेभ्यः ओम सर्वदेवीगणेभ्यः स्वाहा सर्वदेवीगणेभ्यः। पद्मपत्रायताक्षी गम्भीरावर्पणाभिस्तनभरनिका शुक्लवस्त्रोत्तरीया सा लक्ष्मी दिव्यै गजेन्द्रै मणिमयखचितै स्नापिता हेमकुन्दै नित्यं स्थापनमहस्ता वसतु मम गृहे सर्वमाङ्गल्ययुक्ता। श्री श्रियं सुकृतेन भवनेश्वरलक्ष्मी पापात्मनं कृतधियां हृदये सुबुद्धि। तोर उठून Thank you.